एकविंशः परिच्छेदः विभीषणाभीष्टप्रदानम् इत्युक्त्वा पश्यतस्तस्य पुरस्तादेव रेणुकः अन्तर्दधे महादेवम् चिन्तयन्नन्तरात्मना अन्तर्हिते तदा तस्मिन् मुनिराश्चर्यसङ्कुलः तच्छास्त्रप्रवणो भूत्वा समवर्तत संयमी य इदं शिवसिद्धान्तम् वीरशैवमतं परम् शृणोति शुद्धमनसा स याति परमां गतिम् स्वच्छन्दाचाररसिकः स्वेच्छानिर्मितविग्रहः आससाद पुरीं लङ्काम् रेणुको गणनायकः तमागतं महाभागम् सर्वागमविशारदम् विभीषणः समालोक्य गेहं प्रावेशयन्निजम् भद्रासने निजे रम्ये निवेश्य गणनायकम् अर्घ्यपाद्यादिभिः सर्वैः उपचारैरपूजयत् पूजितेन प्रसन्नेन रेणुकेन निरूपितः निशसाद तदभ्यासे स निजासनमाश्रितः आबभाषे गणेन्द्रं तम् कृताञ्जलिर्विभीषणः मानुषाकारसम्पन्नम् साक्षात् शिवमिवापरम् रेणुकत्वं गणाधीश शिवज्ञानपरायणा
अवतीर्णं महिमेनाम् अवतीर्णं महिमेनाम् इति सम्यक् श्रुतं मया इति सम्यक् श्रुतं मया मद्भाग्यगौरवादद्या मद्भाग्यगौरवादद्या समायास्त्वं पुरीमिमाम् समायास्त्वं पुरीमिमाम् कथं भाग्यविहीनानाम् कथं भाग्यविहीनानाम् सुलभास्युर्भवादृशाः सुलभास्युर्भवादृशाः मत्समो नास्ति लोकेषु मत्समो नास्ति लोकेषु भाग्यातिशयवत्तया भाग्यातिशयवत्तया यस्य गेहं स्वयं प्राप्तो यस्य गेहं स्वयं प्राप्तो भवान् साक्षान् महेश्वरः भवान् साक्षान् महेश्वरः कृतार्था मे पुरी हेषा कृतार्था मे पुरी हेष्या कृतार्थो राक्षसान्वयः कृतार्थो राक्षसान्वयः जीवितं च कृतार्थं मे जीवितं च कृतार्थं मे यस्य त्वं दृष्टिगोचरः यस्य त्वं दृष्टिगोचरः इति ब्रुवाणं कल्याणम् इति ब्रुवाणं कल्याणम् राक्षसेन्द्रं गणेश्वरः राक्षसेन्द्रं गणेश्वरः बभाषे सस्मितो वाणीम् बभाषे सस्मितो वाणीम् विश्वोल्लासकरीं शुभाम् विश्वोल्लासकरीं शुभाम् विभीषणमहाभागा विभीषणमहाभागा जाने त्वां धर्मकोविदम् जाने त्वां धर्मकोविदम् त्वां विना कस्य लोकेषु त्वां विना कस्य लोकेषु जायते भक्तिरीदृशी जायते भक्तिरीदृशी समस्तशास्त्रसारज्ञम् समस्तशास्त्रसारज्ञम् सर्वधर्मपरायणम् सर्वधर्मपरायणम् अध्यात्मविद्यानिरतम् अध्यात्मविद्यानिरतम् आहुस्त्वां राक्षसेश्वरा आहुस्त्वां राक्षसेश्वरा त्वदीयधर्मसम्पत्तिम् त्वदीयधर्मसम्पत्तिम् श्रुत्वाहं विस्मिताशयः श्रुत्वाहं विस्मिताशयः व्रजन् कैलासमचलम् व्रजन् कैलासमचलम् त्वदन्तिकमुपागतः त्वदन्तिकमुपागतः प्रीतोऽस्मि तव चारित्रैः प्रीतोऽस्मि तव चारित्रैः शोभनैर्लोकविश्रुतैः शोभनैर्लोकविश्रुतैः
दास्यामि ते वरं साक्षात् दास्यामि ते वरं साक्षात् प्रार्थयस्व यथेप्सितम् प्रार्थयस्व यथेप्सितम् इति प्रसादसुमुखे इति प्रसादसुमुखे भाषमाणे गणेश्वरे भाषमाणे गणेश्वरे प्रणम्य परया प्रीत्या प्रणम्य परया प्रीत्या व्याजहार विभीषणः व्याजहार विभीषणः आगमानुग्रहादेव आगमानुग्रहादेव भवतः शिवयोगिनः भवतः शिवयोगिनः दुर्लभाः सर्वलोकानां दुर्लभः सर्वलोकानां समपद्यन्त सम्पदः समपद्यन्त सम्पदः तथापि प्रार्थनीयं मे तथापि प्रार्थनीयं मे किञ्चिदस्ति गणेश्वर किञ्चिदस्ति गणेश्वर सुकृते परिपक्वे हि सुकृते परिपक्वे हि स्वयं सिद्ध्यति वाञ्छितम् स्वयं सिद्ध्यति वाञ्छितम् रावणो हि मम भ्राता रावणो हि मम भ्राता माहेश्वर शिखामणिः माहेश्वर शिखामणिः अदृष्टशत्रुसम्बाधम् अदृष्टशत्रुसम्बाधम् शशास हि जगत्प्रयम् शशास हि जगत्त्रयम् यस्य प्रतापमतुलम् यस्य प्रतापमतुलम् सोढुमक्षतशक्तयः सोढुमक्षतशक्तयः इन्द्रादयः सुरा सर्वे इन्द्रादयः सुराः सर्वे राज्यलक्ष्म्या वियोजिताः राज्यलक्ष्म्या वियोजिताः स तु कालवशेनैव स तु कालवशेनैव स्वचरित्रविपर्ययात् स्वचरित्रविपर्ययात् रणे विष्णुवतारेण रणे विष्णुवतारेण रामेण निहतोऽभवत् रामेण निहतोऽभवत् स तु रामशराविद्धः स तु रामशराविद्धः कण्ठस्खलितजीवितः कण्ठस्खलितजीवितः अवशिष्टं समालोक्य अवशिष्टं समालोक्य मामवादीत्सु दुःखितः मामवादीत्सु दुःखितः विभीषण विशेषज्ञा विभीषण विशेषज्ञा महाबुद्धे सुधार्मिका महाबुद्धे सुधार्मिका अवशिष्टोऽसि वंशस्य अवशिष्टोऽसि वंशस्य रक्षसां भाग्यगौरवात् रक्षसां भाग्यगौरवात् वयमज्ञानसम्पन्ना वयमज्ञानसम्पन्ना
ईदृशीं तु गतिं प्राप्ता ईदृशीं तु गतिं प्राप्ता दुस्तरा हि विधिस्थितिः दुस्तरा हि विधिस्थितिः नवकं लिङ्गकोटीनां नवकं लिङ्गकोटीनां प्रतिष्ठाप्यमिह स्थले प्रतिष्ठाप्यमिह स्थले इति सङ्कल्पितं पूर्वम् इति सङ्कल्पितं पूर्वम् मया तदवशिष्यते मया तदवशिष्यते कोटिषट्कं तु लिङ्गानां कोटिषट्कं तु लिङ्गानां मया साधु प्रतिष्ठितम् मया साधु प्रतिष्ठितम् कोटित्रयं तु लिङ्गानां कोटित्रयं तु लिङ्गानां स्थापनीयमतस्त्वया स्थापनीयमतस्त्वया इति तस्य वचः श्रुत्वा इति तस्य वचः श्रुत्वा दीनबुद्धेर्मरिष्यतः दीनबुद्धेर्मरिष्यतः तथा साधु करोमीति तथा साधु करोमीति प्रतिज्ञातं मया तथा प्रतिज्ञातं मया तथा युगपच्छिवलिङ्गानां युगपच्छिवलिङ्गानां कोटित्रयमनुत्तमम् कोटित्रयमनुत्तमम् प्रतिष्ठाप्यं यथा शास्त्रम् प्रतिष्ठाप्यं यथा शास्त्रम् इति मे निश्चयो भवत् इति मे निश्चयो भवत् लिङ्गकोटित्रयस्येह लिङ्गकोटित्रयस्येह युगपत् स्थापनाविधौ युगपत्स्थापनाविधौ अविदन्नेकमाचार्यम् अविदन्नेकमाचार्यम् अहमेवमवस्थितः अहमेवमवस्थितः शिवशास्त्रविशेषज्ञा शिवशास्त्रविशेषज्ञा शिवज्ञाननिधिर्भवान् शिवज्ञाननिधिर्भवान् आचार्यभावमासाद्य आचार्यभावमासाद्य मम पूरय वाञ्छितम् मम पूरय वाञ्छितम् तस्येति वचनं श्रुत्वा तस्येति वचनं श्रुत्वा राक्षसेन्द्रस्य धीमतः राक्षसेन्द्रस्य धीमतः तथेति प्रतिशुश्राव तथेति प्रतिशुश्राव सर्वज्ञो गणनायकः सर्वज्ञो गणनायकः तत्र सन्तुष्टचित्तस्य तत्र सन्तुष्टचित्तस्य पौलस्त्यस्येष्टसिद्धये पौलस्तस्येष्टसिद्धये कोटित्रयं तु लिङ्गानां कोटित्रयं तु लिङ्गानां यथा शास्त्रं यथा विधि यथा शास्त्रं यथा विधि
त्रिकोट्याचार्यरूपेण त्रिकोट्याचार्यरूपेण स्थापितं तेन तत्क्षणे स्थापितं तेन तत्क्षणे तादृशं तस्य माहात्म्यम् तादृशं तस्य माहात्म्यं समालोक्य विभीषणः समालोक्य विभीषणः प्रणनाम मुहुर्भक्त्या प्रणनाम मुहुर्भक्त्या पादयोस्तस्य विस्मितः पादयोस्तस्य विस्मितः प्रणतं विनयोपेतं प्रणतं विनयोपेतं प्रहृष्टं राक्षसेश्वरम् प्रहृष्टं राक्षसेश्वरम् अनुगृह्य स्वमाहात्म्यात् अनुगृह्य स्वमाहात्म्यात् रेणुकोऽन्तर्हितोऽभवत् रेणुकोऽन्तर्हितोऽभवत् विभीषणोऽपि हृष्टात्मा विभीषणोऽपि हृष्टात्मा रेणुकस्य प्रसादतः रेणुकस्य प्रसादतः शिवभक्तिरसासक्तः शिवभक्तिरसासक्तः स्थिरराज्यमपालयत् स्थिरराज्यमपालयत् रेणुकोऽपि महातेजाः रेणुकोऽपि महातेजाः सञ्चरन् क्षितिमण्डले सञ्चरन् क्षितिमण्डले प्रच्छन्नश्च प्रकाशश्च प्रच्छन्नश्च प्रकाशश्च परमाद्वैतभावितः परमाद्वैतभावितः कांश्चिद्दृष्टिनिपातेन कांश्चिद्दृष्टिनिपातेन करुणारसवर्षिणा करुणारसवर्षिणा अपरानुपदेशेन अपरानुपदेशेन शिवाद्वैताभिमर्शिना शिवाद्वैताभिमर्शिना अन्यांश्च सहवासेन अन्यांश्च सहवासेन समस्तमलहारिणा समस्तमलहारिणा कृतार्थयञ्जनान् कृतार्थयञ्जनान् सर्वान् कृतिनः पक्वकर्मिणः सर्वान् कृतिनः पक्वकर्मिणः दर्शयित्वा निजाधिक्यम् दर्शयित्वा निजाधिक्यम् शिवदर्शनलालसः शिवदर्शनलालसः खण्डयित्वा दुराचारान् खण्डयित्वा दुराचारान् पाषण्डान् भिन्नदर्शनान् पाषण्डान् भिन्नदर्शनान् यन्त्रमन्त्रकलासिद्धान् यन्त्रमन्त्रकलासिद्धान् विमतान् सिद्धमण्डलान् विमतान् सिद्धमण्डलान् विजित्य स्वप्रभावेन
विजित्य स्वप्रभावेन स्थापयित्वा शिवागमान् स्थापयित्वा शिवागमान् आजगाम निजवासम् आजगाम निजावासम् कोल्लिपाक्याभिधं पुरम् कोल्लिपाक्याभिधं पुरम् तत्र सम्भावितः सर्वैः तत्र सम्भावितः सर्वैः जनैः शिवपरायणैः जनैः शिवपरायणैः सोमनाथाभिधानस्य सोमनाथाभिधानस्य शिवस्य प्रापमन्दिरम् शिवस्य प्राप मन्दिरम् पश्यतां तत्र सर्वेषां पश्यतां तत्र सर्वेषां भक्तानां शिवयोगिनां भक्तानां शिवयोगिनां तन्वानो विस्वयं भावैः तन्वानो विस्वयं भावैः तुष्टाव परमेश्वरम् तुष्टाव परमेश्वरम् देवदेव जगन्नाथ देवदेव जगन्नाथ जगत्कारण कारण जगत्कारण कारण ब्रह्म विष्णुसुराधीश ब्रह्म विष्णुसुराधीश वन्द्यमान पदाम्बुज वन्द्यमान पदाम्बुज संसार नाटक भ्रान्ति संसार नाटक भ्रान्ति कला निर्वहण प्रदा कला निर्वहण प्रदा समस्त वेद वेदांत समस्त वेद वेदांत परिबोधित वैभव परिबोधित वैभव संसार वैद्य सर्वज्ञा संसार वैद्य सर्वज्ञा सर्वशक्ति निरंकुश सर्वशक्ति निरंकुश सच्चिदानंद सर्वस्व सच्चिदानंद सर्वस्व परमाकाश विग्रह परमाकाश विग्रह समस्त जगदाधारा समस्त जगदाधारा ज्योतिर्लिंग विजृंभणा ज्योतिर्लिंग विजृंभणा सदाशिवमुखानेक सदाशिवमुखानेक दिव्यमूर्तिकलाधरा दिव्यमूर्तिकलाधरा गुणत्रय पदातीत गुणत्रय पदातीत मलत्रय विनाशना मलत्रय विनाशना जगत्प्रय विलासात्मन् जगत्त्रय विलासात्मन् श्रुतित्रय विलोचना श्रुतित्रय विलोचना पाहि मां परमेशाना पाहि मां परमेशाना पाहि मां पार्वतीपते पाहि मां पार्वतीपते त्वदाज्ञया मयैतावत् त्वदाज्ञया मयैतावत्
कालमात्रं महीतले कालमात्रं महीतले आचारि भवदुक्तानाम् आचारि भवदुक्तानाम् आगमानां प्रसिद्धये आगमानां प्रसिद्धये अतः परं स्वरूपं ते अतः परं स्वरूपं ते प्राप्तुकामोऽस्मि शङ्कर प्राप्तुकामोऽस्मि शङ्कर अन्तरं देहि मे किञ्चित् अन्तरं देहि मे किञ्चित् अनुकम्पा विशेषतः अनुकम्पा विशेषतः इत्युक्ते गणनायकेन सहसा लिङ्गात् ततः शाङ्करात् इत्युक्ते गणनायकेन सहसा लिङ्गात् ततः शाङ्करात् वत्सा गच्छ महानुभाव भवतो भक्त्या प्रसन्नोऽस्म्यहम् वत्सा गच्छ महानुभाव भवतो भक्त्या प्रसन्नोऽस्म्यहम् इत्युच्चैरगदाद्वचस्तनुभृताम् आश्चर्यमासीत् तदा इत्युच्चैरगदाद्वचस्तनुभृताम् आश्चर्यमासीत् तदा दिव्यो दुन्दुभिराननादगगने पुष्पं ववर्षुर्गणाः दिव्यो दुन्दुभिराननादगगने पुष्पं ववर्षुर्गणाः श्रुत्वा लिङ्गाद्वचनमुदितं शाङ्करं सानुकम्पम् श्रुत्वा लिङ्गाद्वचनमुदितं शाङ्करं सानुकम्पम् संहृष्टात्मा गणपतिरथो ज्योतिषा दीप्यमानः संहृष्टात्मा गणपतिरथो ज्योतिषा दीप्यमानः जातोत्कण्ठैः परमनुचरैः योगिभिः स्तूयमानो जातोत्कण्ठैः परमनुचरैः योगिभिः स्तूयमानो ज्योतिर्लिङ्गं परमनुविशत् स्वप्रकाशं तदानीम् ज्योतिर्लिङ्गं परमनुविशत् स्वप्रकाशं तदानीम् लीने तस्मिन् शाङ्करे स्वप्रकाशे लीने तस्मिन् शाङ्करे स्वप्रकाशे दिव्याकारे रेणुको सिद्धनाथे दिव्याकारे रेणुको सिद्धनाथे सर्वो लोको विस्मितोऽभूत् तदानीं सर्वो लोको विस्मितोऽभूत् तदानीं शैवी भक्तिः सप्रमाणा बभूव शैवी भक्तिः सप्रमाणा बभूव श्रीवेदागमवीरशैवसरणिं श्रीषट्स्थलोद्यन्मणिम् श्रीवेदागमवीरशैवसरणिं
श्रीषट्स्थलोद्यन्मणिम् श्रीजीवेश्वरयोगपद्मतरणिं श्रीगोप्यचिन्तामणिम् श्रीजीवेश्वरयोगपद्मतरणिम् श्रीगोप्यचिन्तामणिम् श्रीसिद्धान्तशिखामणिं लिखयिता यस्तं लिखित्वा परान् श्रीसिद्धान्तशिखामणिं लिखयिता यस्तं लिखित्वा परान् श्रुत्वा श्रावयिता स याति विमलां भुक्तिं च मुक्तिं पराम् श्रुत्वा श्रावयिता स याति विमलां भुक्तिं च मुक्तिं पराम् इति विभीषणाभीष्टप्रदानम् ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्रीशिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायां शिवाद्वैतविद्यायां शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्यसंवादे श्रीरेणुकागस्त्यसंवादे वीरशैवधर्मनिर्णये वीरशैवधर्मनिर्णये श्रीशिवयोगिशिवाचार्यविरचिते श्रीशिवयोगिशिवाचार्यविरचिते श्रीसिद्धान्तशिखामणौ श्रीसिद्धान्तशिखामणौ विभीषणाभीष्टवरप्रदानप्रसङ्गो नाम विभीषणाभीष्टवरप्रदानप्रसङ्गो नाम एकविंशतितमः परिच्छेदः एकविंशतितमः परिच्छेदः।